दशमस्कन्धः अथ षड्विंशोऽध्यायः 26th chapter from श्लोका 15. नन्द उवाच श्रूयतामेव चो गोपा ये तु शङ्का च वोर्भके एनं कुमारमुद्दिश्य गर्गो मे यदुवाचः वर्णास्त्रय किलास्यासन् गृह्णतो अनुयुगं तनोः शुक्लो रक्तस्तथा पीतः इदानीं कृष्णतां गतः रागयं वसुदेवस्य क्वचित् जातः तवात्मजः वासुदेव इति श्रीमान् अभिज्ञा सम्प्रचक्षते बहूनि सन्ति नामानि रूपाणि च सुतस्य ते गुणकर्माणुरूपाणि तान्यहं वेद नो जनाः केशवस्येय आधास्यते गोपगोकुलनन्दनः अनेन सर्वदुर्गाणि योऽयम् अञ्जस्तरिष्यथ
एतस्मिन् महाभागाः किं कुर्वन्ति मानवाः नारयो अभिभवन्त्येतान् विष्णुपक्षानि वासुराः तस्मात् नन्दकुमारोऽयम् नारायण समो गुणैः श्रिया कीर्त्यानुभावेन तत्कर्मसु न विस्मयः इत्यद्धामां समादिश्य स्वर्गे च स्वगृहं गते अन्ये नारायणस्य अंशम् कृष्णम् अक्लिष्टकारिणम् इत्यर्थामां समादिश्य गर्गे च स्वगृहं गते मन्ये नारायणस्य अंशं कृष्णम् अक्लिष्टकारिणम् इति नन्दवच श्रुत्वा गर्गगीतं व्रजौकसः इष्टश्रुतानुभावास्ते कृष्णस्य अमित तेजसः आनन्दमानच्युः कृष्णं च गतविस्मयाः देवे वर्षति यज्ञविप्लवरुषा वज्राश्मपर्शानिलैः नीदत्पालपशुस्त्रि आत्मशरणम् दृष्ट्वानुकम्प्युत
विस्मयन् आगतं विस्मयन् दृष्ट्वागतं विस्मयन् उत्पाटीककरेण शैलमबलो उत्पादेककरेण शैलमबलो उत्पादेककरेण शैलमबलो नीलोच्छिलीन्द्रं यथा नीलोच्छिलीन्द्रं यथा नीलोच्छिलीन्द्रं यथा बिभ्रद्गोष्ठमपान् महेन्द्रमदभित् बिभ्रद्गोष्ठमपान् महेन्द्रमदभित् बिभ्रद्गोष्ठमपान् महेन्द्रमदभित् येयान्न इन्द्रो गवान् वीरान् इन्द्रो गवान् वीरान् इन्द्रो गवान् देवे वर्षति यज्ञविप्लवर्षा वज्रास्त्रवर्षानिलैः श्रीदत्तालपशुस्त्रि आत्मशरणम् दृष्ट्वानकं विस्मयन् उत्पादेककरेण शैलमबलो नीलोच्छिलीन्द्रं यथा बिभ्रद्गोष्ठमपान् महेन्द्रमदभित् वीरान् इन्द्रो गवान् श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे षड्विंशोऽध्यायः पूर्वार्धे षड्विंशोऽध्यायः पूर्वार्धे षड्विंशोऽध्यायः इति श्रीमद्भागवते